Yes. ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः सम्रेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरा शुचि अतिनिर्घनश्यामं नलिनायलोचनवासं रां पुण्डरीकाक्षं तेन सनातो भवाम्यहम्। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोर्यं पुण्डरीकाक्ष पुनातुं पुण्डरीकाक्ष पुनातुं पुण्डरीकाक्ष पुनातु। आचमन हेतु जल लीजिए। ओम केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। ओम ऋषिकेशाय नमः। गोविंदाय नमः। हाथ धो लीजिए। ओम फिर से जल लीजिए विनियोग हेतु। ओम पृथ्वी इति मंत्रस्य मेरु पृष्ठा ऋषिः सुतलं छन्दः कूर्मो देवता आसन पवित्र करणे विनियोगः। इसके हाथ में जल लीजिए और जहाँ बैठे चारों तरफ छिड़किए। ओम पृथ्वी त्वया धृता लोका देवी तं विष्णुना धृता तं च धारया मां देवी पवित्रं कुरु च आसनम। दीप प्रज्वलित कर सकते हैं। दीपो ज्योतिः परम ब्रह्म दीपो ज्योतिर्जनार्दन दीपो हरतु मे पापं शुभ दीप नमोस्तुते। शुभं करोतु कल्याणम् आरोग्यं सुख संपदं शत्रुबुद्धि विनाशाय च दीप ज्योतिर्नमोस्तुते। पुष्प अक्षत लेकर के ज्योति को प्रणाम करें। वहनि देवाय दीपात्राय नमः। बोधिदीपे स्वरूपं त्वं कर्म साक्षी अविघ्न यावत् पूजां समृद्धि साधना कर्म समाप्ति तावत् त्वं सुस्थिरो भव। दीपेभ्यो नमः। पुष्पक्षतानि च समर्पयामि। अब बाएं हाथ की हथेली पे जल लीजिए और दाहिने हाथ से इसको ढक लीजिए। ओम अपासर्पन्तु ते भूता ये भूता भुवि संस्थिता ये भूता विगन्कर्तारस्ते नश्यन्तु शिव आज्ञया पाक्रमान्तु भूतानि पिशाचाः सर्वतो दिशं सर्वेषाम् अविरोधेन ब्रह्मकरं समारम्भे। ओम प्राच्ये नमः, आग्नेय नमः, दक्षिणाय नमः, नैऋत्ये नमः, पश्चिमे नमः, वायुव्ये नमः, उदिते नमः, ईशान्ये नमः, ऊर्ध्वाय नमः, भूमि नमः। बाएं पैर की एड़ी से 3 बार पृथ्वी पे प्रहार कीजिए। जहाँ शिखा होती है हाथ रखिए। शिखा बंधन हेतु ये प्रक्रिया। ओम चिद्रूपिणी महामाये दिव्य तेजा समन्विते इष्ट देवी शिखा मध्ये तेजो वृद्धिं कुरुष्व मे। दाएं हाथ में पुष्प अक्षत ले लीजिए और स्वस्ति वाचन करते हैं। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पते दधातु। पया पृथिव्यां पयौषधीषु पयो दिवि अंतरिक्षे पयोधाः पयास्वती प्रदिशन्तु मय्यम्। ॐ विष्णोरराटमसि विष्णु षण्पत्रेष्टो विष्णु स्यूवसि विष्णु ध्रुवसि वैष्णवमसि विष्णवे त्वा। ॐ अग्निदेवता वासुदेवता सूर्यो देवता चंद्रमा देवता वस्वो देवता रुद्रो देवता आदित्य देवता मरुतो देवता विश्वदेवा देवता बृहस्पति देवता इंद्रो देवता वरुणो देवता। ॐ द्यौः शांतिः अंतरिक्षगुं शांतिः पृथिवी शांतिः आपः शांतिः औषधया शांतिः वनस्पतयः शांतिः विश्वदेवाः शांतिः ब्रह्म शांतिः सर्वगुं शांति शांतिरेव शांतिः सामा शांतिरेधि। ॐ यतो यतः समीहसे ततो नो अभयं कुरु शं न कुरु प्रजाभयो भयं न पशुभय सुशान्ते भवतु। ॐ विश्वानि देव सविता दुरितानि परासुव यद्भद्रं तन्न आसुव। ॐ शान्ति। शान्तिः शान्तिः। सर्वारिष्ट शान्तिर्भवतु मे तद् शान्ति भवतु। हाथ जोड़ें, सिर झुका करके स्मरण करें गणेश जी और अन्य देवी देवताओं को प्रणाम करते हैं, आशीर्वाद प्राप्त करते हैं। श्रीमन महागणाधिपतये नमः। लक्ष्मी नारायणाभ्याम नमः। उमा महेश्वराभ्याम नमः। वाणी हिरण्यगर्भाभ्याम नमः। शची पुरंदराभ्याम नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। प्रधानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो ऋषिभ्यो नमः। सर्वेभ्यो गुरुभ्यो नमः। ओम सिद्धि बुद्धि सहिताय श्रीमन्महागणाधिपतये। ॐ सुमुखशेकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायका धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजानना। द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नः तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्न उपशान्तये। अभीप्सितार्थ सिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। वक्रतुण्ड महाकाय कोटिसूर्ये समप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां अमङ्गलं येषां हृदयस्थ भगवान्। मंगलाये तनोहरि शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिः ध्यानगम्यं वन्दे विष्णु भयहरं सर्वलोकैकनाथं। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेति अङ्घ्रियुगं स्मरामि। लाभास्तेषां जयस्तेषां कुतस्तेषां पराजयः। येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरा तत्र श्रीविजयो भूति ध्रुवा नीतिर्मति मम। सर्वेषु आरम्कारेषु त्रया त्रिभुवनेश्वराः देवाः दिशन्तु नः सिद्धिं ब्रह्मीशान जनार्दनाः। विश्वेशं माधवं ढुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिमाम्। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये। स्तुति करें नवग्रह देवताओं की। ॐ ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहु केतवः सर्वे ग्रहा शांतिकरा भवन्तु। सर्वे ग्रहा शांतिकरा भवन्तु। सर्वे ग्रहा शांतिकरा भवन्तु। माँ की पूजा करते हैं। दुर्गा माता जी का ध्यान हाथ में पुष्प ले लीजिए। ॐ कालाभ्याभाम कटाक्षै हरिकुल भयदां मौलिबद्धिन्दूरेखां शङ्खं चक्रं कृपानं त्रिशिखम् अपि करहि उदवन्तीं। त्रिनेत्रां स्कन्दाधिरूढा त्रिभुवन्नखिलं तेजसा पूरयन्तीं ध्याये दुर्गा जयाख्यां त्रिदशा परिवृतां सेवितां सिद्धिकां मही। ॐ विद्युद्दामा समप्रभां मृगपतियस्कन् स्थितां भीषणां कन्याभिकरवालखेटविलसत्हस्ताभियासेविताम् हस्तैश्चक्रगदाशिखेटविशिखां चापं गुणं तर्जनीं बिभ्राणमनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। शशिधरां दुर्गां त्रिनेत्रां भजे। शशिधरां दुर्गां त्रिनेत्रां भजे। ज्ञानं। हाथ जोड़ें, हाथ में पुष्प लेकर के माँ भगवती का आवाहन करें। माँ आओ, आ जाओ माँ। आगस्त्वं महादेवी स्थाने च अत्र स्थिरा भव, यावत् पूजां करिष्यामि तावत् त्वं सन्निधो भव। श्री जगदम्बायै दुर्गा देव्यै नमः। दुर्गा देवीं आवाहयामि। आवाहनार्थे पुष्पांजलिं समर्पयामि। अम्मा को आसन प्रदान करें, पुष्प लेकर के प्रार्थना करें। अनेक रतन संयुक्तं नानागणि नानामणि गणान्वितं इदं हेममयं दिव्यं आसनं प्रतिगृहीतां श्री जगदम्बायै दुर्गा देव्यै नमः। आसनार्थे पुष्पाणि समर्पयामि। माँ के चरण धुलाएं। पाद्योपाद्यं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। हाथों में अर्घ्य जल प्रदान करें। चंदन पुष्प अक्षत युक्त ये अर्घ्य। हस्तो अर्घ्यम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। अब आचमनी हेतु जल प्रदान करें। आत्मन्यम जलम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। स्नान हेतु जल अर्पण करें। स्नानार्थं जलम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। पंचामृत स्नान माँ भगवती को करवाएं। पंचामृत स्नानं समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। पंचामृत स्नानम् उपरांते आत्मन्यं जलम समर्पयामि। अब जल में थोड़ा गंध डाल करके भगवती माँ को अर्पण करें। स्नान हेतु गंधोदक स्नानम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। गंधोदक समर्पयामि। गंधोदक स्नानम उपरांते आत्मन्यं जलम समर्पयामि। शुद्ध जल से स्नान कराएं। शुद्धोदक स्नानम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। शुद्धोदक स्नानान्ते आत्मन्यं जलम समर्पयामि। वस्त्र उपवस्त्र कंचुकियम माँ भगवती को भेंट करें। वस्त्रम उपवस्त्रम कंचुकियम च समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। वस्त्रान्ते आत्मन्यं जलम समर्पयामि। अब चंदन का तिलक माँ भगवती को अर्पण करें। चंदनम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै। हरिद्राचूर्ण भगवती माँ को अर्पण करें। हरिद्राचूर्णम समर्पयामि। श्री जगदम्बायै दुर्गा देव्यै नमः। कुमकुम का तिलक माँ भगवती को अर्पण करें। श्री जगदम्बायै दुर्गा देव्यै नमः। कुमकुमम समर्पयामि। सिंदूर का तिलक माँ भगवती को लगाएं। सिंदूरम समर्पयामि श्री जगदम्बायै दुर्गा देव्यै। पुष्पमाला अर्पण करें। पुष्पमालां समर्पयामि श्री जगदम्बायै दुर्गा देव्यै। धूप दिखाएं और हाथ धो लें। धूपम अग्रापयामि श्री जगदम्बायै दुर्गा देव्यै नमः। हस्त प्रक्षालनं करोमि। दीपक दिखाएं और फिर हाथ धो लें। दीपम दर्शयामि श्री जगदम्बायै दुर्गा देव्यै नमः। हस्त प्रक्षालनं करोमि। नैवेद्य माँ भगवती को अर्पण करें। नैवेद्यम निवेदयामि श्री जगदम्बायै दुर्गा देव्यै नमः। नैवेद्यान्ते आचमनीयं जलं समर्पयामि श्री जगदम्बायै दुर्गा देव्यै नमः। अब ऋतु के फल जो है माँ भगवती को अर्पण करें। ऋतु फलानि समर्पयामि श्री जगदम्बायै दुर्गा देव्यै नमः। फलान्ते आचमनीयं जलं समर्पयामि श्री जगदम्ब दुर्गा देव्यै नमः। द्रव्य दक्षिणा माँ को अर्पण करें। दक्षिणां समर्पयामि श्री जगदम्बायै दुर्गा देव्यै। तांबूलं समर्पयामि श्री जगदम्बायै दुर्गा देव्यै। कर्पूर प्रज्वलित कर लें और आरती करें। कर्पूरार्तिकयं समर्पयामि श्री जगदम्बायै दुर्गा देव्यै। एक प्रदक्षिणा माँ के चारों तरफ करें। प्रदक्षिणां समर्पयामि श्री जगदम्बायै दुर्गा देव्यै। हाथों में पुष्प लेकर के पुष्पांजलि बनाकर अंजलि में पुष्प लेकर माँ को अर्पण करें। मंत्र पुष्पांजलि समर्पयामि श्री जगदम्बायै दुर्गा देव्यै। हाथ जोड़े नमस्कार करें। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्री जगदम्बायै दुर्गा देव्यै नमः। नमस्कारान् समर्पयामि। अब प्रार्थना करें क्षमा याचना हेतु। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। श्री जगदम्बायै दुर्गा देव्यै नमः। क्षमा याचनां समर्पयामि। हाथ में जल लेकर के ये कहते हुए चरणों में छोड़ दें। ओम तत्सत ब्रह्म अर्पणम अस्तु। ओम विष्णवे नमः। ओम विष्णवे नमः। ओम विष्णवे। विनियोग हेतु हाथ में जल लीजिए। ओम दिव्यः कवचम विनियोगः। ओमस्या श्री चंडी कवचस्य ब्रह्मा ऋषि अनुष्टुप् छंदा चामुंडा देवता अंगन्याय सोक्ता मात्रो बीजं दिग्बंध देवतः तत्त्वं श्री जगदम्बा प्रीत्यर्थे सप्तति पाठं दत्त्वेन जपे विनियोगः। ॐ नमः चंडिकायै। मार्कण्डेय उवाच। ॐ यत्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यत्नातत्केचिद् आख्यातं तत् मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तत्शृणुष्व महामुनि। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च। सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिधात्री च नवदुर्गा प्रकीर्तिताः। उक्तानि एतानि नामानि ब्रह्मणैव महात्मना अग्निनां दीयमानस्तु शत्रुमध्ये गतोरणि विषमे दुर्गमे चैव भयाताः शरणं गताः। न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि येषु भक्त्या स्मृता नूनं तेषां वृद्धि प्रजायते। ये त्वाम् स्मरन्ति देवेषु रक्षसे तात न संशया। प्रेतसंस्था तु चामुण्डा वाराही महिषासना इन्दरी समारूढा वैष्णवी गरुडासना महेश्वरी वृषारूढा कौमारी शिशिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी परिवृषवाहन ब्राह्मी हंसमारूढा सर्वाभरणभूषिता इत्येता मातराः सर्वः सर्वयोगसमन्विताः नाना आभरण शोभादा नानारत्न उपशोभिताः दृश्यन्ते रथमारूढा दिव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं चामुचलायुधं खेटकं तोमरं चैव परशुं पाशमिव च कुन्तायुधं त्रिशूलं च शारङ्गम् आयुधम् उत्तमं दिव्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्ति आयुधानि इत्थं देवानां च हिताय वै। नमस्ते अस्तु महारुद्र महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशने। त्राहि मां देवी दुष्प्रेक्ष्य शत्रूणां भयवर्धनि प्राच्यां रक्षतु मामेन्द्रि आग्नेयामग्निदेवता दक्षिणे वतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद वायव्यां मृगवाणी उदीच्यां पातु कौमारी ईशानां शूलधारिणी ऊर्ध्वं ब्रह्माणि रक्षेद अधस्ताद् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहन। जया मे चाग्रता पातु विजया पातु पृष्ठता अजिता वामपा सर्वे तु दक्षिणे चापराजिता शिखामुद्योतनी रक्षेतु मामूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवो रक्षेतु यशस्वनी त्रिनेत्रा च भ्रुवोर्मध्ये यं घण्टा च नासिके शङ्खनी चक्षुषो मध्ये श्रोत्रयो द्वारवासिनी कपौलो कालिका रक्ष्येत कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जीवायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिघां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरि नीलग्रीवा बहिः कण्ठे नलिकां नलकुबरी स्कन्धो खड्गनी रक्षेद् बाहु मे वज्रधारिणी हस्तो दण्डनी रक्षेत् अम्बिका चाङ्गुलीषु च नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेत् महादेवी मनः शोकविनाशिनी हृदय ललिता देवी उदरे शूलधारिणी नाभौ च कामनी रक्षेत् गुह्यं गुहेश्वरी तथा पूतना कामिका मीढं गुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जङ्गे महाबला रक्षे सर्वकामप्रदायिनी गुल्फ्यो नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान्दष्टा कराली चाकेशाश्चैवम् ऊर्ध्वकेशनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसानि अस्ति मेदांसि पार्वती अन्त्राणि कालरात्रि च पित्तं च मुकुटेश्वरी पद्मावती पदं कोशे कपे चूडामणिस्तथा ज्वालामुखी नख ज्वालामभिद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायां छत्रेश्वरी तथा अहङ्कारं मनो बुद्धिं रक्षेत मे धर्मधारिणी प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभन रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजतमा चैव रक्षेत नारायणी सदा आयुरक्षतो वाराही धर्मं रक्षतु वैष्णवी यशा कीर्तिं च लक्ष्मीं च धनविद्यां च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेत पशून मे रक्षचण्डिके पुत्रान् रक्षेत महालक्ष्मीः भार्यां रक्षतु भैरवी। पन्थानं सुपथा रक्षेत मार्गं श्रीं करीं तथा राजद्वारे महालक्ष्मी विजया सर्वथा स्थिता। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पदमेकं न गच्छेत तु यदि चेत् शुभमात्मना कवचेनावृता नित्यं यत्र यत्रैव गच्छति तत्र तत्र अर्थलाभश्च विजया सार्वकामिका। यं यं चिन्तयति कामं तं तं प्राप्नोति निश्चितम्। परमैश्वर्यम् अतुलं प्राप्स्यति भूतले पुमान् निर्भयो जायते मर्त्यः। संग्रामेषु अपराजिता त्रैलोक्ये तु भवेत् पूज्या कवचेन आवृता पुमान्। इदं तु देव्या कवचं देवानामपि दुर्लभं या पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः। दैवी कला भवेत् तस्या त्रैलोक्येषु अपराजिता जीवेद् वर्षशतं साग्रम् अपामृत्यु विवर्जितः। नश्यन्ति व्याधया सर्वे लूता विस्फोटक आदया स्थावरं जङ्गमं चैव कृत्रिं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूतराखेतराशैव जलजाचाः उपदेशिताः। सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षरा घोरा डाकिन्यश्च महाबलाः। ग्रहभूत पिशाचश्च यक्ष गन्धर्व राक्षसाः ब्रह्म राक्षस वेताला कूष्माण्डा भैरवादया नश्यन्ति दर्शनात् तस्या कवचे हृदि संस्थिते मानोन्नति भवेद। राज्ञा तेजो वृद्धिकरं परं यशसा वृध्यते सोऽपि कीर्तिमण्डित भूतले। जपे साक्षतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते काशीलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रकी। देहान्ते परमं स्थानं यशुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादता लभते परमं रूपं शिवेन सह मोदते। ॐ दिव्या कवचम। पुनः हाथ में जल ले लीजिए विनियोग। अथ अर्गला स्तोत्रं विनियोगः। ॐ अस्या श्री अर्गला स्तोत्रमन्त्रस्य विष्णु ऋषि अनुष्टुप् छन्दः श्रीमहालक्ष्मीः देवता श्रीजगदम्बा प्रीतये सप्तती पाठङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डे वासुदेवाय। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमस्ते। जय त्वं देवी चामुंडे जय भूतार्तिहारिणी सर्व जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटविद्रावी विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि विशो देहि महिषासुरविनाशि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि विशो देहि रक्तबीजवदे देवी चण्डमुण्ड विनाशनि। रूपं देहि जयं देहि यशो देहि विशो देहि शुम्भस्यैव निशुम्भस्य धूम्रक्षस्य च मर्दनि। रूपं देहि जयं देहि यशो देहि विशो देहि वन्दिता अङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि विशो देहि अचिन्त्या रूपचरिते सर्वशत्रु विनाशिनि। रूपं देहि जयं देहि यशो देहि विशो देहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि विशो देहि स्तुवद्भयो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशनि। रूपं देहि जयं देहि यशो देहि विशो देहि चण्डिके सततं ये त्वाम् अर्चयन्ति इह भक्तिता। रूपं देहि जयं देहि यशो देहि विशो देहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि विशो देहि देहि विदेहि बलमुच्यकैः। रूपं देहि जयं देहि यशो देहि विशो देहि देहि। देहि कल्याणं विदेहि परमां श्रियं। रूपं देहि जयं देहि यशो देहि दिशो जहि। सुर असुर शिरो रत्ना चरणे अम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि दिशो जहि। प्रचण्ड दैत्य दर्पघने चण्डिके प्रणतायनि। रूपं देहि जयं देहि यशो देहि दिशो जहि। चतुर्भुजे चतुर्वक्त्रा संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि। कृष्णेन संस्तुते देवी शश्वद्भक्तया सदाम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि। हिमाचलासुता नाथा संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि। इन्द्राणि पति सद्भाव पूजिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी प्रचण्ड दोर्दण्ड दैत्ये दर्प विनाशनि। रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी भक्तजना उत्ताम दत्त आनन्दुद्यम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि। पत्नी मनोरमा देहि मनोवृत्ता अनुसारणीं तारणीं दुर्ग संसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेत् नरा सा तु सप्तती संख्या वरं वाप्नोति सम्पदाम्। ओम देव्या अगला स्तोत्रम कृष्ण जल्दी जी हाथ में। अथ कीलकं योग अस्या श्रीकीलकमन्त्रस्या शिवर्षि अनुष्टुप्छन्दः। श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तती पाठाङ्गत्वेन जपेह। ॐ नमः चण्डिकायै मार्कण्डेवाच। ॐ विशुद्ध्यानदेहाय त्रिवेदी दिव्यचक्षुषे श्रिया प्राप्तिनिमित्ताय समासो मार्गधारिणे। सर्वमेतद्विजानीयात् मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परा। सिद्ध्यन्ति उचाटना आदीनि वस्तूनि सकलानि अपि पतेन सत्वतां देवी स्तोत्रमात्रेण सिद्ध्यति। नामन्तरो नाौषधं तत्र न किञ्चिदपि विद्यते। विना जाप्येन सिद्ध्येत सर्व उचाटनादिकम्। समग्राणि अपि सिद्ध्यन्ति लोकशङ्कामिमां हर। कृत्वा निमन्त्रयामास सर्वमेवं शुभम्। स्तोत्रं वै चण्डिकाया तु तच्च गुप्तं चकार सा। समाप्ति न च पुण्यस्य तां यथावत् नियन्त्रयाणां सोऽपि क्षेमम् अवाप्नोति सर्वम् एवं न संशया। कृष्णायां वा चतुर्दश्याम् अष्टमायां वा समाहिता। ददाति प्रतिगृह्णाति नान्यथा एषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। यो निष्किलां विदायैनां नित्यं जप्ति संस्फुटं सा सिद्धा सा गणः सोऽपि गन्धर्वो जायते नरः। न चैव अपि अट्टा तस्य भयं क्वापि ह जायते। नापा मृत्युवशं याति मृतो मोक्षम् अवाप्नुयात्। ज्ञात्वा प्रारभ्ये कुर्वीता न कुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यम् इदं शुभम्। शनैः तु जप्यमाने अस्मिन् स्तोत्रे सम्पत्ति उच्चकैः भवति एव समग्रापि तथा प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्ये आरोग्य सम्पदः। शत्रुहानि परो मोक्षा स्तूयते सा न किं जनैः। ॐ ॐ तन्त्रोक्तं रात्रि सूक्तम्। ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो अतुलां तेजसः प्रभु। ब्रह्मोवाच। त्वं स्वः त्वं स्वदा त्वं हि वषट्कारा स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता समात्रा स्थिता नित्या यानुचार्या विशेषता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वया एतद्धार्यते विश्वं त्वया एतत्सृज्यते जगत् त्वया एतत् पाल्यते देवी त्वम् असि अन्ते च सर्वदा। विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवृतिरूपान्ते जगतोऽस्या जगन्मयी महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महापुरी। प्रकृतिस्त्वं च सर्वस्या गुणत्रया विभावनी कालरात्रि महारात्रि मोहरात्रि च दारुणा त्वं श्री त्वं ईश्वरी त्वं ह्री त्वं बुद्धि बोधिलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्ति अशान्त्यैव च। खड्गनी शूलनी घोरा गदनी चक्रनी तथा शङ्खनी चापनी बाणा भुशुण्डी परिघा सौम्या सौम्येतर आशेषा सौम्येभ्या तु अतिसुन्दरी परा प्राणाम परमा त्वमेवा परमेश्वरी। यच्च किञ्चित् क्वचिद् वस्तु सतसत्त्वाखिलात्मिके तत्ते सर्वस्य या शक्ति सा त्वं की स्तूयसे तदा। यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीता कस्त्वां स्तोतुम् ईह ईश्वरा। विष्णुशरीरग्रहणम् अहम् ईशाना इव च कारितास्ते यतो अता त्वां का स्तोतुं शक्तिमां भवेत्। सा त्वमित्थं प्रभावै स्वै उदारे देवि संस्तुता मयातौ दुराधर्षो असुरो मधुकैटभौ। प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुम् अतो महासु। तन्त्रोक्तं देवी सूक्तम्। नमो दिव्ये महादेव्ये शिवायै सततं नमः नमः प्रकृत्ये भद्रायै नियताः प्रणतास्मतां रुद्रायै नमो नित्याय गौर्यधात्रे नमो नमः। ज्योत्स्नायै चेन्दुरपिण्ये सुखायै सततं नमः कल्याणे प्रणतां विद्यै सिद्ध्यै कुर्मो नमो नमः। नृत्यै भूभृतां लक्ष्मी सर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै तारायै सर्वकारिण्यै ख्यातै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्ये अतिरुद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै दिव्ये कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतना इति अभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु अक्षान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्ति देव्यै नमो नमः। इति रूपेण या कृष्णम् एतद्व्याप्यास्थिता जगत्, नमस्तस्यै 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 नमो नमः। अस्तुतासुरैः पूर्वमभीष्टात् संशयात् तथा सुरेन्द्रेन्दिनेषु सेविता, करोतु सा ना शुभेतु ईश्वरि शुभानि भद्राणि अभियन्तु चापदा। या साम्प्रतं च उद्वद्यत्येतापितैः अस्माभिः ईशा चासुरैः नमः। हाँ जी, कल्पना जी आप हाँ जी, जी सर। हाँ यस करिए। नमः शिवाभ्यां नवयौवनाभ्यां परस्परालिष्टवपुर्धराभ्यां नगेन्द्र कन्या वृषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्भारिमुख्यैर्विविन्दिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां परमौसुताभ्यां पञ्चाक्षरी पञ्चवेशिताभ्यां प्रपंच सृष्टि स्थिति संहताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां अतिसुन्दराभ्यां अत्यन्तमासात्तरगम्भीराभ्यां अशेषलोकैकहितकराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शुभाभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शुभाभ्यां शुभपहाभ्यमस्ये लोकैकविशेषिताभ्याम् अङ्कुटिताभ्यां श्रुतिसंवृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशङ्काभमुखाम्बुजाभ्यां નમો નમઃ શંકર પાર્વતીભ્યામ. બેન, તમારું બંધ કરી દે ને, કોણ બોલે છે? ડબલ અવાજ આવે છે, પ્લીઝ બંધ કરી દો તમારું. નમઃ શિવાભ્યામ જટલિન્દરાભ્યામ જરામૃતિભ્યામ ચ વિવર્જિતાભ્યામ જનાર્દનાબ્જોદ્ભવ પૂજિતાભ્યામ નમો નમઃ શંકર પાર્વતીભ્યામ નમઃ શિવાભ્યામ પશુપાલકાભ્યામ જગ્રત્રૈરક્ષણબૃહદભ્યામ સમસ્તદેવાસુરપૂજિતાભ્યામ નમો નમઃ શંકર પાર્વતીભ્યામ. સ્તોત્રમ ત્રિસંધ્યમ શિવ પાર્વતીભ્યામ ભક્ત્યા પઠેत् દ્વાદશકમ નરોય સ સર્વ સૌભાગ્ય ફલાની ભુક્તે સતાયુરંતે શિવલોકે મેતિ. ઇતિ શ્રીમદ શંકરાચાર્ય વિરચિતમ શ્રી ઉમા મહેશ્વર સ્તોત્ર સંપૂર્ણમ. हाँ जी सर। बहुत अच्छा, बहुत अच्छा कल्पना जी, आप बहुत अच्छा। Thank you. स्तुति बहुत अच्छा था। ધન્યવાદ સર. ચાલો. જ્યોતિબેન હાજર છો? हाँ, किसने बोलना है? હા, જ્યોતિબેન હાજર છો ને? હા, જ્યોતિબેન, ગરબો લઈ લ્યો એક. તમને અનમ્યુટ કરી દઉં. अनम्यूट हो जाइए। જ્યોતિબેન, અનમ્યુટ થઈ જાઓ, તમે થઈ શકશો. થઈ ગઈ. હા. ठीक है। હે જગજનની, હે જગદંબા, આદ્ય શક્તિ સુન અરજી અંબા. હે જગજનની, હે જગદંબા, આદ્ય શક્તિ સુન અરજી અંબા. હોય ભલે દુઃખ મેરુ સરીખા, રંજ એનો નવ થાવા દેજે. રજ સરીખા દુઃખ જોઈ બીજાના, રજ સરીખા દુઃખ જોઈ બીજાના, રોવાને બે આંસુ દેજે. હે જગજનની, હે જગદંબા, હે જગજનની, હે જગદંબા. ધૂપ બનીને સુગંધ દેજે, ધૂપ બનીને સુગંધ દેજે, રાખ બની ઉડી જાવા દેજે. બળું છતાં હું બાળું ન કોઈને, બળું છતાં હું બાળું ન કોઈને, જીવન સુગંધી મારું કરજે. હે જગજનની, હે જગદંબા, હે જગજનની, હે જગદંબા. આત્મા કોઈનો આનંદ પામે, ભલે સંતાપી લે મુજ આતમને. આત્મા કોઈનો આનંદ પામે, ભલે સંતાપી લે મુજ આતમને. આનંદ એનો અખંડ રે જો, આનંદ એનો અખંડ રે જો. કંટક દે મને પુષ્પો એને, હે જગ જનની, હે જગદંબા, હે જગ જનની, હે જગદંબા. કોઈના તીરનું નિશાન બનીને દિલ મારું વિંધાવા દેજે. કોઈના તીરનું નિશાન બનીને દિલ મારું વિંધાવા દેજે. કા સહી લઉં કા કરુણા કોઈને, કા સહી લઉં કા કરુણા કોઈને, ઘાયલ થઈ પડી રેવા દેજે. હે જગ જનની, હે જગદંબા, હે જગદનની, હે જગદંબા. અમૃત મળે યા ના મળે મુજને, અમૃત મળે યા ના મળે મુજને, અમૃતમય તું આશીષ દેજે. ઝેર જીવનના પીહું જાણું, ઝેર જીવનના પીહું જાણું, પચાવવાની શક્તિ દેજે, પચાવવાની શક્તિ દેજે. હે જગ જનની, હે જગદંબા, હે જગ જનની, હે જગદંબા. શક્તિ દેજે, ભક્તિ દેજે, શક્તિ દેજે, ભક્તિ દેજે. દુનિયાના દુઃખ સહેવાની શાંતિ દુર્લભ માને ચરણે, શાંતિ દુર્લભ માને ચરણે. મા મને તું ખોડે લેજે. હે જગ જનની, હે જગદંબા, હે જગ જનની, હે જગદંબા. બોલો શ્રી અંબે માત કી જય. જ્યોતિબેન ધન્યવાદ. हाँ जी सर। हाँ जी मेहता साहब। आरती के लिए जी यस। आज एक बहन ने लक्ष्मी माता जी की आरती के लिए रिक्वेस्ट डाली थी। ठीक है, लक्ष्मी माता जी की आरती की नहीं आती वैसे। हाँ है ना, आरती का मतलब है किसी को विदा करना, है ना। करने कर दो, लेकिन गुजराती लोग करते हैं, कहते हैं मारवाड़ी लोग लक्ष्मी माता की आरती करते हैं। कर दो, कर दो, कोई बात नहीं। आरती व्हाट्सएप पे डाला था उन्होंने, ये सुनाइए। ठीक है। नीराञ्जनं सुमङ्गल्यं कर्पूरेण समन्वितं चन्द्र अर्कवहनि सदृशं महादेवी नमोऽस्तुते। जय लक्ष्मी माता मैया, जय लक्ष्मी माता, तुमको निस दिन सेवत, मैया जी को निस दिन सेवत, हरि विष्णु विधाता। जय लक्ष्मी माता उमा रमा। ब्रह्मा तुम ही जग माता। सूर्य चंद्रमा ध्यावत, सूर्य चंद्रमा ध्यावत, नारद ऋषि गाता। जय लक्ष्मी माता। दुर्गा रूप निरंजनी, सुख संपत्ति दाता। जो कोई तुमको ध्यावत, जो कोई माँ को मनावत, रिद्धि सिद्धि धन पाता। ओम जय लक्ष्मी माता। तुम पाताल निवासिनी, तुम ही शुभ दाता। कर्म प्रभाव प्रकाशिनी, कर्म प्रभाव प्रकाशिनी, भवनिधि की त्राता। जय लक्ष्मी माता। जिस घर में तुम रहती, सब सद्गुण आता। सब संभव हो जाता, सब संभव हो जाता, मन नहीं घबराता। ओम जय लक्ष्मी माता। तुम बिन यज्ञ न होते, वस्त्र न हो पाता। खान पान का वैभव, खान पान का वैभव, सब तुमसे आता। जय लक्ष्मी माता। शुभ गुण मंदिर सुंदर क्षीरोदधि जाता। रतन चतुर्दश तुम गुण, रतन चतुर्दश तुम गुण, कोई नहीं पाता। जय लक्ष्मी माता। महालक्ष्मी जी की आरती जो कोई नर गाता। पुरे आनंद समाता, पुरे आनंद समाता, पाप उतर जाता। जय लक्ष्मी माता, जय लक्ष्मी माता। मैया जय लक्ष्मी माता। तुमको निस दिन सेवत, मैया जी को निस दिन सेवत, हरि विष्णु धाता। जय लक्ष्मी माता। ओम जय लक्ष्मी माता। ओम जय लक्ष्मी माता। महालक्ष्मी च विद्महे, अष्टलक्ष्मी च धीमहि, तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्मी च विद्महे, विष्णु पत्न्यै च धीमहि, तन्नो लक्ष्मी प्रचोदयात्। महालक्ष्म्यै च विद्महे, सर्वशक्त्यै च धीमहि, तन्नो देवी प्रचोदयात्। विसर्जन। चलिए जी, हाथ में पुष्प अक्षत ले लीजिए। ब्रह्मलोके गतो ब्रह्मा, कैलाशे च महेश्वरः, वैकुण्ठे च गतो विष्णु, देवाः स्वर्गे च संस्थिता। सूर्या कलिङ्गदेशे च यामुनं चन्द्रमा गतः, मंगला चापि अयोध्यायां, कैलाशे च बुधो गता, सिन्धुदेशे गतो जीवा, शुक्रभोज करे तथा, शनि सौराष्ट्रदेशे च राहुदेशे मलेच्छगे, केतु च पर्वते देशे पाताले पन्नगा गताः, सर्वे गच्छन्तु स्वस्थानि भक्तगणा हिताय च। हाथ रोक लीजिए, पीछे से बोलिए। लक्ष्मी गणपति चाइव भक्त गणा ग्रहे स्थितौ। फिर से शुरू कीजिए। गच्छ गच्छ सुश्रेष्ठा संस्थानी परमेश्वरा यमा ब्रह्माद्यो देवासु तत्र गच्छ हुताश्यना। प्रार्थना करें, क्षमा याचना हेतु माँ, हम आपके बच्चे हैं, आपकी शरण में माँ, सदैव आपके वरदान हमारे सिर पे बने रहे। हमारी जो भी पाठ पूजा में, साधना में त्रुटि हुई हो, गलती हुई हो, बच्चा जान करके क्षमा करना और हमारा कल्याण करना माँ। अपराधत्राणि क्रियन्ते अहर्निशं मया दासायमिति मां मत्वा क्षमस्व परमेश्वरि। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरि। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितं मया देवी परिपूर्णं सदा। अपराधशतं कृत्वा जगदम्बेति च उच्चरेत् यां गतिं संवाप्नोति न तां ब्रह्मादया सुराः। सापराधात्मि शरणं प्राप्स्यत्वां जगदम्बिके इदानीम् अनुकम्पयाहं यथा सति तथा कुरु। अज्ञानस्य विस्मृतेः भ्रान्त्या यत्न्यूनम् अधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरि। कामेश्वरी जगन्मातः सच्चिदानंद विग्रहे ग्रहाण स्वामी मां प्रीत्या प्रसीद परमेश्वरि। गुह्यति गुह्य गोप्त्री त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी तत्प्रसादात् सुरेश्वरि। यत्क्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। प्रसीद परमेश्वरी। प्रसीद परमेश्वरी। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ नमः पार्वती पतये। हर हर महादेव हर। दीदी जी नमस्ते। नमस्ते भाई, नमस्ते। गुरुजी नमस्ते। प्रणाम गुरुजी। प्रणाम प्रणाम। कल्पना दीदी नारायण नारायण। नमस्ते गुरुजी, नमस्ते नमस्ते गुरुजी। धन्यवाद। नारायण नारायण। धन्यवाद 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 धन्यवाद। Thank you. धन्यवाद सबको, धन्यवाद सभी को। नारायण धन्यवाद। नारायण नारायण। नारायण नारायण। नारायण नारायण। જય સર અને મહેતા સરનો ठीक है। ખૂબ આભાર। मेहता साहब धन्यवाद धन्यवाद। ठीक है। जय यादव जी धन्यवाद। सुसप्तनाम। दीपावली की तो आरती करते हैं ना महालक्ष्मी की। नारायण नारायण दीदी। नारायण नारायण। नारायण नारायण। नारायण नारायण। ठीक है, बंद करते हैं सब। ठीक है, धन्यवाद सभी। जी गुरु जी गुरु। धन्यवाद धन्यवाद सर। हरिओम सर, हरिओम। हरिओम हरिओम।